ॐ श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहृतिमन्तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्ते क्रियादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे पञ्चमः पाठः गतपाठः प्रवृत्तः अस्मिन् पञ्चमे पाठे। तत्र सर्वादौ तावत् बन्धने इति धातुः पठितः। अस्य बध्नाति बबन्धिथ बबन्ध बन्ध बन्धारो भंस्यति बधान् अभांसीत् इत्यादीनि रूपाणि विशिष्टानि दृष्टानि। ततः वृङ्सम्भक्तौ ग्रन्थविमोचनप्रतिहर्षयोः मन्थविलोडने शन्थग्रन्थसन्दर्भे कुन्थसंश्लेषणे कुथ इत्यपि कैश्चित् पठ्यते। नाम दुर्गाचार्यमते कुथ इति अपि भवति। मृदक्षोदे मृड च नाम क्षोदार्थकः मृड इति धातुरपि भवति। गुधरोषे कुशनिष्कर्षे एते धातवः अस्माभिः पठिताः। ततः तत्र निरः कुशः इति सूत्रमेकं पठितम्। अस्य सूत्रस्य अर्थः दृष्टः। निरः परात् कुशः वलादेः आर्धधातुकस्य इड् वा स्यात् इति अर्थः दृष्टः। निष्कोषिता निष्कोष्टा निरकोषीत् निरकुक्षत् इति इड् विकल्पपूर्वकतया अत्र रूपाणि दृष्टानि। तदनन्तरं क्षुभसञ्चलने अणभतुभहिंसायां क्लिशु विबाधने अशभोजने उध्रस उञ्छे एते च धातवः तत्र पठिताः। उध्रस इत्यत्र केचन तु उकारः इति संज्ञकः इति कथयन्ति। उकारः अयं धात्ववयवभूत एव इति च कथयन्ति। समीचीनम्। अतः तत्र उध्रसाञ्चकार इत्यादीन्यपि रूपाणि भवन्ति इति केषाञ्चन मते। गतपाठस्य अन्ते व्याख्यायाः इमाः पङ्क्तयः अस्माभिः पठिताः। कुशनिष्कर्षे निरः कुशः आर्धधातुकस्येड्वलादेः इत्यनुवर्तते। स्वरतिसूति इत्यतः वेति च तदाह। निरः परादिति निरकुक्षदिति इडभावपक्षे शल इति क्ष इति भावः अशभोजने आशेति द्विहल्भावान्ननुडिति भावः इति एतावान् तत्र व्याख्याभागः अपि अस्माभिः पठितः। अयं पञ्चमः पाठः क्रियादिप्रकरणस्य अस्माकं क्रमे प्रवृत्तः अभूत्। अधुना तावत् क्रियादिप्रकरणस्यास्य षष्ठः पाठः अस्माकं क्रमे आरब्धः भवति। तत्र अग्रिमः धातुः पठनीयः अस्ति। सः च भवति एवम्। ईश आभीक्ष्ण्ये इति अस्मिन् अर्थे अयं धातुः भवति। तत्र आभीक्ष्ण्यं नाम पुनः पुनः करणम् अथवा अतिशयेन करणम् इति भवति। तत्र लटि रूपाणि द्रष्टव्यानि सन्ति, परन्तु मूले सत्यं मूले आभीक्ष्ण्यार्थः अपि उच्यमानः अस्ति। पौनः पुण्यं भृशार्थो वा आभीक्ष्ण्यम् इति आभीक्ष्ण्यशब्दस्य अयमर्थः भवति। अपि च ईश आभीक्ष्णे इति धातुना सह नाम यस्य धातोः पठनेन षष्ठस्य क्रियादिप्रकरणस्य षष्ठस्य पाठस्यापि आरम्भः भवति। तत्र लटि इष्णाति इष्णीतः इष्णन्ति इष्णासि इष्णीथः इष्णीथ
इष्णामि, इष्णीवः, इष्णीमः इति इमानि रूपाणि भवन्ति। ततः मूले इष्णात् इति एकं दत्तमेव अस्ति। कथयति तासि तीषसः, कथमस्ति सूत्रं समग्रं, तीषसः लुभरुषरिषः इति इड्विकल्पम् आशङ्क्य आह तीषसहेत्यत्रेति। तत्र मूले अस्ति खलु तीषसः इत्यत्र सहिना साहचर्यात् अकारविकरणस्य तौदादिकस्य एव इषेर्ग्रहणं न तु इष्यति इष्णात्योः इत्याहुः। सम्यक्। अतः इड्विकल्पः अत्र न भवति इति भावः। एवं खलु व्याख्याता कथयति सहेति शपानिर्देशबलेन भौवादिकस्य एव सः धातुरत्र निर्दिष्टः तत्साहचर्यात् तौदादिकस्य एव इषेर्ग्रहणम् अकारविकरणत्वसामान्यादिति भावः। एवं खलु। अतः तत्र इट् सहितानि रूपाणि भवन्ति। एषिता, एषितारौ, परन्तु ततः पूर्वं लिट् अपि अस्ति खलु। लिटः रूपाणि आदौ वदामः। इयेष, ईषतुः, ईषुः, इयेषिथ, ईषथुः, ईषा, इयेष, ईशिव, ईशिम। अधुना लुट् अस्ति। अतः अत्र इडागमः न भवति इति प्रतिपाद्यते। अतः एषिता, एषितारौ, एषितारः, एषितासे, एषितासि, एषितास्थः, एषितास्थ, एषितास्मि, एषितास्वः, एषितास्मः इति इमानि रूपाणि भवन्ति। अग्रे कथयति इषेस्तकारे श्यन् प्रत्ययादिति मूले द्रष्टव्यम्। ततः पूर्वं किमुक्तं मूले वस्तुतस्तु इष्णातेरपि इड्विकल्पः उचितः। तथा च वार्तिकम् इषेस्तकारे शन् प्रत्ययात् प्रतिषेधः इति। कथयति शन् प्रत्ययः यस्मात् इति बहुव्रीहेः। एवं खलु। शन् विकरणपठितात् इषेः तकारे परे तीषसः इति विधिर्न इत्यर्थः। इष्णातेः तकारे इड्विकल्पः फलित इति भावः। एक तत्र निषेधः कृतः चेत् अत्र विकल्पः फलितः। अतः पक्षे इड्रहितानि रूपाणि अपि अत्र शक्यन्ते इति उच्यते। अतः एष्टा, एष्टारौ, एष्टारः, एष्टासि, एष्टास्थः, एष्टास्थ, एष्टास्मि, एष्टास्वः, एष्टास्मः इति इमानि अपि रूपाणि भवन्ति इति भावः इत्यस्ति। ततः अस्तु, अग्रे लृट् लकारः भवति, तस्य रूपाणि वदामः। एषिष्यति, एषिष्यतः, एषिष्यन्ति, एषिष्यसि, एषिष्यथः, एषिष्यथ, एषिष्यामि, एषिष्यावः, एषिष्यामः। लोटि इष्णातु, इष्णीतात्, इष्णीताम्, इष्णन्तु, इष्णात्, इषाण हलश्नशानद्धौ इष्णीतम्, इष्णीत, इष्णानि, इष्णाव, इष्णाम। लङि ऐष्णात्, ऐष्णीताम्, ऐष्णन्, ऐष्णाः, ऐष्णीतम्, ऐष्णीत, ऐष्णाम्, ऐष्णीव, ऐष्णीम। विधिलिङि इष्णीयात्, इष्णीयाताम्, इष्णीयुः, इष्णीयाः, इष्णीयातम्, इष्णीयात, इष्णीयाम्, इष्णीयाव, इष्णीयाम। आशीर्लिङि इष्यात्, इष्यास्ताम्, इष्यासुः, इष्याः, इष्यास्तम्, इष्यास्त, इष्यासम्, इष्यास्व, इष्यास्म। लुङि ऐषीत्, ऐशिष्टाम्, ऐशिषुः, ऐषीः, ऐशिष्टम्, ऐशिष्ट, ऐशिषम्, ऐशिष्व, ऐशिष्म। लृङि ऐशिष्यत्, ऐशिष्यताम्, ऐशिष्यन्, ऐशिष्यः, ऐशिष्यतम्, ऐशिष्यत, ऐशिष्यम्, ऐशिष्याव, ऐशिष्याम इति इमानि रूपाणि भवन्ति। अग्रिमः धातुः अधुना अत्र द्रष्टव्यः वर्तते। विषविप्रयोगे, विप्रयोगार्थे विष इति धातुः पठ्यमानः अस्ति। को नाम विप्रयोगः इति चेत् नाम यदा
उपयोगः न भवति, तदा तस्य वस्तुनः अपाकरणं निष्कासनं वा तादृशे अर्थे। अतः विष्णाति विष्णीतः विष्णन्ति एवं खलु। विष्णासि विष्णीथः विष्णीथः विष्णामि विष्णीवः विष्णीमः लिटि। विवेश विविशतुः विविशुः विवेशिथ विविशथुः विविशा विवेश विविशिव विविशिम लुटि। वेष्टा इति रूपं मूले प्रदत्तं दृश्यते। वेष्टा वेष्टा नाम अनिट् अयं धातुः। अतः वेष्टा वेष्टारौ वेष्टारः वेष्टासि वेष्टास्थः वेष्टास्थ वेष्टास्मि वेष्टास्वः वेष्टास्मः लृटि। वेक्षति वेक्षतः वेक्षन्ति वेक्षसि वेक्षथः वेक्षथा वेक्ष्यामि वेक्ष्यावः वेक्ष्यामः लोटि। विष्णात् विष्णीतात् विष्णीतां विष्णन्तु विषाण विष्णीतात् विष्णीतं विष्णीत विष्णानि विष्णाव विष्णाम लङि। अविष्णात् अविष्णाताम् अविष्णन् अविष्णाः अविष्णीतम् अविष्ण नैव पुनः वदामि प्रथमपुरुषम्। अविष्णात् अविष्णीताम् अविष्णन् अविष्णाः अविष्णीतम् अविष्णीता अविष्णाम् अविष्णीव अविष्णीम विधिलिङि। विष्णीयात् विष्णीयातां विष्णीयुः विष्णीयाः विष्णीयातं विष्णीयात विष्णीयां विष्णीयाव विष्णीयाम आशीर्लिङि। विष्यात् विष्यास्तां विष्यासुः विष्याः विष्यास्तं विष्यास्ता विष्यासं विष्यास्व विष्यास्म लुङि। अविक्षत् अविक्षताम् अविक्षन् अविक्षः अविक्षतम् अविक्षता अविक्षम् अविक्षाव अविक्षाम इति लृङि। अवेक्षत् अवेक्षताम् अवेक्षन् अवेक्षः अवेक्षतम् अवेक्षता अवेक्ष्यम् अवेक्ष्याव अवेक्ष्याम इति इमानि रूपाणि भवन्ति। अग्रे धातुः वर्तते प्रूष। अत्र पादटिप्पणीकारः लिखति पुस्तकान्तरेषु तु सर्वत्र तृष इति ह्रस्वोपदः पाठः एव उपलभ्यते। भवतु नाम अस्माकं पुरतः पाठः वर्तते प्रूष इति। प्रूष प्लुष स्नेहसेवनपूर्णेषु अर्थेषु वर्तते। एकमेकं रूपमपि द्वयोः प्रदत्तं वर्तते, पृष्णाति प्लुष्णाति। अस्तु, व्याख्याता कथयति आद्यो दीर्घोपदः नाम बालमनोरमाकारः दीर्घोपदत्वमेव प्रतिपादयति। अस्तु, रूपाणि वदामः। एवं पुआदिनां ह्रस्वः इति ह्रस्वः भवेत् खलु, अतः पृष्णाति इति कथयति। पृष्णाति पृष्णीतः पृष्णन्ति पृष्णासि पृष्णीथः पृष्णीथा पृष्णामि पृष्णीवः पृष्णीमः लिटि। पुप्रोष पुप्रुषतुः पुप्रुषुः पुप्रोषिथ पुप्रुषत्थुः पुप्रुषा पुप्रोष पुप्रुषिव पुप्रुषिम लुटि। प्रोषिता प्रोषितारौ प्रोषितारः प्रोषितासि प्रोषितास्थः प्रोषितास्था प्रोषितास्मि प्रोषितास्वः प्रोषितास्मः लृटि। प्रोषिष्यति प्रोषिष्यतः प्रोषिष्यन्ति प्रोषिष्यसि प्रोषिष्यथः प्रोषिष्यथा प्रोषिष्यामि प्रोषिष्यावः प्रोषिष्यामः लोटि। पृष्णातु पृष्णीतात् पृष्णीतां पृष्णन्तु पृषाण पृष्णीतात् पृष्णीतं पृष्णीत पृष्णानि पृष्णाव पृष्णाम लङि। अपृष्णात् अपृष्णीताम् अपृष्णन् अपृष्णाः अपृष्णीतम् अपृष्णीता अपृष्णाम् अपृष्णीव अपृष्णीम विधिलिङि। पृष्णीयात् पृष्णीयातां पृष्णीयुः पृष्णीयाः पृष्णीयातं पृष्णीयात पृष्णीयां पृष्णीयाव पृष्णीयाम आशीर्लिङि। पृष्यात् पृष्यास्तां पृष्यासुः पृष्याः पृष्यास्तं पृष्यास्त पृष्यासं पृष्यास्व पृष्यास्म लुङि। अप्रोषीत् अप्रोषिष्टाम् अप्रोषिषुः अप्रोषीः अप्रोषिष्टम् अप्रोषिष्टा अप्रोषिषम् अप्रोषिष्व अप्रोषिष्म लृङि। अप्रोषिष्यत् अप्रोषिष्यताम् अप्रोषिष्यन् अप्रोषिष्यः अप्रोषिष्यतम् अप्रोषिष्यत अप्रोषिष्यम् अप्रोषिष्याव अप्रोषिष्याम। ततः प्लुषधातोः रूपाणि अपि वदामः। प्लुष्णाति प्लुष्णीतः प्लुष्णन्ति प्लुष्णासि प्लुष्णीथः प्लुष्णीथ प्लुष्णामि प्लुष्णीवः प्लुष्णीमः लिटि। पुप्लोष पुप्लुषतुः पुप्लुषुः पुप्लोषिथ पुप्लुषत्थुः पुप्लुषा पुप्लोष पुप्लुषिव पुप्लुषिम लुटि।
प्लोषिता प्लोषितारौ प्लोषितारः प्लोषितासि प्लोषितास्थः प्लोषितास्थः प्लोषितास्मि प्लोषितास्वः प्लोषितास्मः लृटि प्लोषिष्यति प्लोषिष्यतः प्लोषिष्यन्ति प्लोषिष्यसि प्लोषिष्यत्थः प्लोषिष्यथः प्लोषिष्यामि प्लोषिष्यावः प्लोषिष्यामः लोटि प्लुष्णात् प्लुष्णीतात् प्लुष्णीतां प्लुष्णन्तु प्लुष्णान् प्लुष्णीतात् प्लुष्णीतं प्लुष्णीत प्लुष्णानि प्लुष्णाव प्लुष्णाम लङि अप्लुष्णात् अप्लुष्णीताम् अप्लुष्णन् अप्लुष्णाः अप्लुष्णीतम् अप्लुष्णीत अप्लुष्णाम् अप्लुष्णीव अप्लुष्णीम विधिलिङि प्लुष्णीयात् प्लुष्णीयातां प्लुष्णीयुः प्लुष्णीयाः प्लुष्णीयातं प्लुष्णीयात प्लुष्णीयां प्लुष्णीयाव प्लुष्णीयाम आशीर्लिङि प्लुष्यात् प्लुष्यास्तां प्लुष्यासुः प्लुष्याः प्लुष्यास्तं प्लुष्यास्त प्लुष्यासं प्लुष्यास्व प्लुष्यास्म लुङि अप्लोषीत् अप्लोषिष्टाम् अप्लोषिषुः अप्लोषीः अप्लोषिष्टम् अप्लोषिष्टा अप्लोषिषम् अप्लोषिष्व अप्लोषिष्म लृङि अप्लोषिष्यत् अप्लोषिष्यताम् अप्लोषिष्यन् अप्लोषिष्यः अप्लोषिष्यतम् अप्लोषिष्यत अप्लोषिष्यम् अप्लोषिष्याव अप्लोषिष्याम इमानि रूपाणि अत्र भवन्ति। अग्रे धातुः अस्ति पुषपुष्टौ पोषिता अर्थात् सेट् अस्ति इति भावः। व्याख्याता कथयति पोषितेति अनिट्सु ष्यन् विकरणस्यैव पुषेः ग्रहणाद् अयं सेड् इति भावः। पुषादितादि इत्यत्र ष्यन् विकरणपुषादेरेव ग्रहणात् अङ् न लुङि अङ् नात्र भवति इति भावः। अपुषत् इति न भवति, अपोषीत् इत्येव लुङि अपि भवति इति भावः। अस्तु, क्रमशः रूपाणि वदामः। तत्र पूष एवं पूष इति खलु पठ्यमानः अस्ति सम्यक्। पुष्णाति पुष्णीतः पुष्णन्ति पुष्णासि पुष्णीथः पुष्णीथः पुष्णामि पुष्णीवः पुष्णीमः लिटि पुपोष पुपुषतुः पुपुषुः पुपोष पुपोषितः पुपुषथुः पुपुष पुपोष पुपुषिव पुपुषिम लुटि पोषिता पोषितारौ पोषितारः पोषितासि पोषितास्थः पोषितास्थः पोषितास्मि पोषितास्वः पोषितास्मः लृटि पोषिष्यति पोषिष्यतः पोषिष्यन्ति पोषिष्यसि पोषिष्यथः पोषिष्यथः पोषिष्यामि पोषिष्यावः पोषिष्यामः लोटि पुष्णातु पुष्णीतात् पुष्णीतां पुष्णन्तु पुषाण पुष्णीतात् पुष्णीतं पुष्णीत पुष्णानि पुष्णाव पुष्णाम लङि अपुष्णात् अपुष्णीताम् अपुष्णन् अपुष्णाः अपुष्णीतम् अपुष्णीत अपुष्णाम् अपुष्णीव अपुष्णीम विधिलिङि पुष्णीयात् पुष्णीयातां पुष्णीयुः पुष्णीयाः पुष्णीयातं पुष्णीयात पुष्णीयां पुष्णीयाव पुष्णीयाम आशीर्लिङि पुष्यात् पुष्यास्तां पुष्यासुः पुष्याः पुष्यास्तं पुष्यास्त पुष्यासं पुष्यास्व पुष्यास्म लङि अपोषीत् अपोषिष्टाम् अपोषिषुः अपोषीः अपोषिष्टम् अपोषिष्टा अपोषिषम् अपोषिष्व अपोषिष्म लृङि अपोषिष्यत् अपोषिष्यताम् अपोषिष्यन् अपोषिष्यः अपोषिष्यतम् अपोषिष्यत अपोषिष्यम् अपोषिष्याव अपोषिष्याम इति इमानि रूपाणि भवन्ति। अग्रे धातुः वर्तते मोषस्ते ये अयमपि सेडेव मोषिता इति। अस्तु, नाम लुटः रूपं दत्तमस्ति मोषिता। लटि वदामः मुष्णाति मुष्णीतः मुष्णन्ति मुष्णासि मुष्णीथः मुष्णीथः मुष्णामि मुष्णीवः मुष्णीमः लिटि मुमोष मुमुषतुः मुमुषुः मुमोषिथ मुमुषथुः मुमुष मुमोष मुमुषिव मुमुषिम लुटि मोषिता मोषितारौ मोषितारः मोषितासि मोषितास्थः मोषितास्था मोषितास्मि मोषितास्वः मोषितास्मः लृटि मोषिष्यति मोषिष्यत्तः मोषिष्यन्ति मोषिष्यसि मोषिष्यत्थः मोषिष्यथः मोषिष्यामि मोषिष्यावः मोषिष्यामः लोटि मुष्णात् मुष्णीतात् मुष्णीतां मुष्णन्तु मुषाण मुष्णीतात् मुष्णीतं मुष्णीत मुष्णानि मुष्णाव मुष्णाम लङि अमुष्णात् अमुष्णीताम् अमुष्णन् अमुष्णाः अमुष्णीतम् अमुष्णीत अमुष्णाम् अमुष्णीव अमुष्णीम विधिलिङि मुष्णीयात् मुष्णीयातां मुष्णीयुः मुष्णीयाः मुष्णीयातं मुष्णीयात मुष्णीयां मुष्णीयाव मुष्णीयाम
आशीलिङ्गि मुष्यात् मुष्यास्तां मुष्यासुः मुष्याः मुष्यास्तं मुष्यास्ता मुष्यासं मुष्यास्व मुष्यास्म लङि अमोषीत् अमोषिष्टाम् अमोषिषुः अमोषीः अमोषिष्टम् अमोषिष्टा अमोषिषम् अमोषिष्व अमोषिष्म लृङि अमोषिष्यत् अमोषिष्यताम् अमोषिष्यन् अमोषिष्यः अमोषिष्यतम् अमोषिष्यत अमोषिष्यम् अमोषिष्याव अमोषिष्याम। समीचीनम्। अग्रे धातुः वर्तते खच। खच भूतप्रादुर्भावे भूतप्रादुर्भावः अतिक्रान्तोत्पत्तिः इति विशिष्य अर्थः कश्चन अत्र उच्यमानः वर्तते। एवं खलु किमुक्तम्? भूतप्रादुर्भावः अतिक्रान्तोत्पत्तिः नाम भूतप्रादुर्भावः नाम अतिक्रान्तोत्पत्तिः इति व्याख्याता तत्र स्पष्टतां कुर्वन् अस्ति। अतिक्रान्तोत्पत्तिः नाम दशममासादौ उत्पत्तियोग्यस्य एकादशादिमासादिषु उत्पत्तिरित्यर्थः। ओहो, तादृशे अर्थे अपि अस्माकं वाङ्मये धातुः अस्ति। पश्यन्तु, प्रयोगः अस्ति। वान्तोऽयमित्येके केचन अयं वकारान्तः अस्ति इति कथयन्ति। अस्तु, कथयति तत्र धातु नाम क्चज्ञाति किं कथमस्ति खच्ज्ञाति खच्ज्ञाति इति मूले लटः एकं रूपं दत्तमस्ति। कथयति नस्यश्चुत्वेन ञ इति भावः न इति श्ना इति प्रकरणस्य यः न अस्ति तस्य श्चुत्वेन ञकारः भवति इति भावः। एवं खलु। अस्तु, लटिरूपाणि वदामः। खज्ञाति खज्ञीतः खज्ञन्ति खज्ञासि खज्ञीथः खज्ञीथ खज्ञामि खज्ञीवः खज्ञीमः अकर्मकः एषः धातुः। ततः लिटि चखाच चखचतुः चखचुः चकच्छित चकच्छित चखचित् चखचिथ चखचथुः चखच चखाच चखच चखचिव चखचिम लुटि खचिता खचितारौ खचितारः खचितासि खचितास्थः खचितास्थ खचितास्मि खचितास्वः खचितास्मः लृटि खचिष्यति खचिष्यतः खचिष्यन्ति खचिष्यसि खचिष्यत्थः खचिष्यथ खचिष्यामि खचिष्यावः खचिष्यामः लोटि खच्ञातु खच्ञीतात् खच्ञीतां खच्यन्तु खचान खच्ञीतात् खच्ञीतं खच्ञीत खच्ञानि खच्ञाव खच्ञाम लङि अखच्ञात् अखच्ञीताम् अखच्ञन् अखच्याः अखच्ञीतम् अखच्ञीत अखच्ञाम् अखच्ञीव अखच्ञीम। ततः विधिलिङ्गलकारे खच्ञीयात् खच्ञीयातां खच्ञीयुः खच्ञीयाः खच्ञीयातं खच्ञीयात खच्ञीयां खच्ञीयाव खच्ञीयाम आशिलिङ्गि खच्चात् खच्चास्तां खच्चासुः खच्चाः खच्चास्तं खच्चास्त खच्चासं खच्चास्व खच्चास्म लुङि अतोहलादेर्लघोः इति स्मर्तव्यम्। अखाचीत अखचीत अखाचिष्टाम् अखचिष्टाम् अखाचिषुः अखचिषुः अखाचीः अखचीः अखाचिष्टम् अखचिष्टम् अखाचिष्ट अखचिष्ट अखाचिषम् अखचिषम् अखाचिष्व अखचिष्व अखाचिष्म अखचिष्म। ततः लुटि अखचिष्यत् अखचिष्यताम् अखचिष्यन् अखचिष्यः अखचिष्यतम् अखचिष्यत अखचिष्यम् अखचिष्याव अखचिष्याम इति इमानि रूपाणि अत्र भवन्ति। अत्र मतभेदः किमुच्यते? वान्तोयमिति मूले उक्तं खलु वान्तोयमित्येके नाम खच्च इति न खव् इति रूपेणापि अयं
धातुः वर्तते इति केचन कथयन्ति। व्याख्याते खवभूतप्रादुर्भावे इत्येवं दन्त्या दन्त्योष्ठ्यान्तम् एके पठन्ति इत्यर्थः। एवं खलु इति अत्र उक्तम्। अग्रे कः विशेषः उच्यमानः अस्ति इति पश्यामः। येषां मते तावत् अयं धातुः वान्तः अस्ति तेषां मतं नाम तेषां मते एतं वान्तत्वम् अथवा एतद् वान्तत्वं पुरस्कृत्य विशेषः अग्रे अधुना उच्यमानः वर्तते। असकृत् श्रुतं सूत्रं, परन्तु ग्रन्थे अधुना पठ्यमानं वर्तते। छ्वोः षूडनुनासिके च, छ्वोः षूडनुनासिके च इति भवति। तत्र छ्वोः इति षष्ठीविभक्तेः द्विवचनान्तं भवति। षूड् इति प्रथमान्तं भवति, प्रथमाविभक्तेः एकवचनान्तं भवति। अनुनासिके इति सप्तम्यन्तं भवति, सप्तमीविभक्तेः एकवचनान्तं। च इति अव्ययपदम्। तत्र अनुनासिकस्य कुज्झरोः इति किं कथयति, व्याख्याता किं कथयति इति पश्यामः। आदौ विग्रहं दर्शयति। छ्व च, ततः अपि पूर्वं किमुक्तं, वान्तोऽयमिति खवभूतप्रादुर्भावे इत्येवं दन्त्योष्ठ्यान्तमेके पठन्ति इत्यर्थः अस्तु। छ्वोः षूडनुनासिके च छ्व व अनयोः द्वन्द्वात् षष्ठी द्विवचनम् इत्यस्ति। छ व च छ्व च व च छ्वौ, तयोः छ्वोः एवं रीत्या इति भावः व्याख्यातुः। छकारात् प्राक् तुकः चुत्वेन, एवं खलु, चकारस्य निर्देशः। षूठ् इति छेदः। श ऊठ् अनयोः समाहारद्वन्द्वात् प्रथमा। चकारेण कुज्झलोः क्ङित्यनुवर्तते। कस्मात्? तदेव सूत्रम्। अनुनासिकस्य कुज्झलोः क्ङिति तदाह सतुक्कस्य इति इत्यादि सूत्रार्थः द्रष्टव्यः। सतुक्कस्य छस्य वस्य च क्रमात् श ऊठ् एतौ आदेशौ स्तः अनुनासिके क्वौ झलादौ च क्ङिति इति। एवं खलु। अतः प्रकृते वस्तुतः लक्ष्यं वर्तते, लक्ष्यसिद्धिः कर्तव्या वर्तते। खौनाति इति इत्यस्ति। तत्र व्याख्याता कथयति, यथा विष्णः प्रश्नः विच्छधातोः प्रच्छधातोः औणादिके नङ् प्रत्यये अन्तरङ्गत्वात् छे च इति तुकी। एवं खलु। औणादिके नङ् प्रत्यये विच्छधातुः कः? विष्णः प्रश्नः इत्यत्र कः? विच्छधातुः प्रच्छधातुश्च। सम्यक् सम्यक्। अन्तरङ्गत्वात् छे च इति तुकी कृते सति सतुक्कस्य छकारस्य शकारः आदेशः। एवं खलु। सतुक्कस्य भवति सः शकारः आदेशः। अतः विष् न प्रश् न इति जायते। इति तु सतुक्कस्य छस्य शकारादेशस्य उदाहरणानि व्याख्यातात् चर्चितवान्। अत्र तु प्रसङ्गः अन्यः एव खलु आरब्धः अस्ति। अतः प्रकृते कथयति, वकारस्य ऊढमुदाहरति इति कथयति। एवं खलु। खौनाति इति कथयति। खव् नाति इति स्थिते वकारस्य ऊठ् ठकारः एते धत्यूढ् इति वृद्धिः इति भावः। एवं खलु। का स्थितिः जायते? ख ऊ नाति, खौ इति वृद्धिः भवति। एते धत्यूढ्सु इत्यनेन वृद्धिः भवति। अतः खौनाति वृद्धिरिति भावः। द्विवचने खौनीतः, बहुवचने खौनन्ति इत्यादि। एवं खलु। तर्हि खौनाति, खौनीतः, खौनन्ति, खौनासि, खौनीथः, खौनीथ, खौनामि, खौनीवः, खौनीमः इति इमानि रूपाणि भवन्ति। एवं किल। चखाव इति लिटः रूपं दत्तमस्ति मूले।
तद्द्रष्टव्यम्। आम्, प्रकृतिस्नानं भवति तावदेव, यतोहि शपः विषयः नास्ति अत्र। शपं प्रबाध्यैव खलु श्ना प्रवर्तते। अस्तु, आम्, तर्हि चखाव चखवतुः चखवुः, चखविथ चखवथुः चखव, चखाव चखव चखविव चखविम। लुटि खविता इति रूपं दत्तमस्ति। खविता, खवितारौ, खवितारः, खवितासि, खवितास्थः, खवितास्थ, खवितास्मि, खवितास्वः, खवितास्मः किल। लृटि खविष्यति, खविष्यतः, खविष्यन्ति, खविष्यसि, खविष्यत्थः, खविष्यथः, खविष्यामि, खविष्यावः, खविष्यामः। लोटि खौनातु, खौनीतात्, खौनीतां, खौनन्तु, खौनीः, खौनीतात्, खौनीतं, खौनीता, खौनानि, खौनाव, खौनाम। लङि अखौनात्, अखौनीताम्, अखौनन्, अखौनाः, अखौनीतम्, अखौनीता, अखौनाम्, अखौनीव, अखौनीम। विधिलिङि खौनीयात्, खौनीयातां, खौनीयुः, नैव अत्र लोटि कश्चन विशेषः उच्यमानः अस्ति खलु। खौ ना हि नाम मध्यमपुरुषे खौ ना हि इति स्थिते हलश्नः शानज्झौ इति शानजादेशमाशङ्क्याः। शानचः परत्वात्। एवम् अयं लोटः विचारः तु त्यक्तः एव अस्माभिः द्रष्टव्यः। किं कथयति मूले? शानचः परत्वात् ऊढीकृते हलन्तत्वाभावान्न शानच् इति। तदेव ऊढकृतः चेत् हलन्तत्वं कथं लभ्यते, तथा चेत् शानजपि न भवति इति भावः। सम्यक्। अतः खौनीः, खौनितात् इत्यादीन्येव रूपाणि अत्र भवन्ति। अस्तु, लङि उक्तानि विधिलिङि वक्तव्यानि, नैव लङि वक्तव्यानि खलु, लङि उक्तानि विधिलिङि वक्तव्यानि। एवं खौनीयात्, खौनीयातां, खौनीयुः, खौनीयाः, खौनीयातं, खौनीयात, खौनीयां, खौनीयाव, खौनीयाम। आशीर्लिङि खव्यात्, खव्यास्तां, खव्यासुः, खव्याः, खव्यास्तं, खव्यास्ता, खव्यासं, खव्यास्व, खव्यास्म। लुङि अखावीत्, अखवीत्, तद् अतो हलादेर् लघु इति स्मर्तव्यम्। अखावीत्, अखवीत्, अखाविष्टाम्, अखविष्टाम्, अखाविषुः, अखविषुः, अखावीः, अखवीः, अखाविष्टम्, अखविष्टम्, अखाविषुः, अखविषुः, अखाविषम्, अखविषम्, अखाविश्व, अखविश्व, अखाविष्म, अखविष्म। लृङि अखविष्यत्, अखविष्यताम्, अखविष्यन्, अखविष्यः, अखविष्यतम्, अखविष्यत, अखविष्यम्, अखविष्याव, अखविष्याम इति इमानि रूपाणि अत्र भवन्ति। समीचीनं। ततः अग्रे अग्रिमः धातुः अस्माभिः द्रष्टव्यः वर्तते। तत्र हेठ च, हेठधातुरपि भूतप्रादुर्भावे वर्तते इत्यर्थः। एवं खलु। ष्टुत्वं हेक्षणाति एवं खलु। ष्टुनाष्टुः इत्यनेन श्नः नकारस्य णकारो भवति इति भावः। रूपाणि वदामः। हेक्षणाति, हेक्षणीतः, हेक्षणन्ति, हेक्षणासि, हेक्षणीथः, हेक्षणीथ, हेक्षणामि, हेक्षणीवः, हेक्षणीमः। एवं किल। स एव अर्थः स्मर्तव्यः अत्र। भूतप्रादुर्भावः अतिक्रान्तोत्पत्तिः इति। मानवः तस्य च व्याख्यायां किमुक्तं? दशममासादौ उत्पत्तियोग्यस्य एकादशादिमासादिषु उत्पत्तिः इत्यर्थः भवतु। स एव अर्थः अस्य धातोः अपि वर्तते इति भावः। हेक्षणाति, हेक्षणीतः, हेक्षणन्ति, एवं किल। हेक्षणासि, हेक्षणीथः, हेक्षणीथ, हेक्षणामि, हेक्षणीवः, हेक्षणीमः इति। जिहेठ, जिहेठतुः, जिहेठुः, जिहेठिथ, जिहेठथुः, जिहेठ, जिहेठ, जिहेठिव, जिहेठिम। लुटि
हेठिता हेठितारो हेठितारः हेठितासि हेठितास्थः हेठितास्थ हेठितास्मि हेठितास्वः हेठितास्मः। ततः लृट् हेठिष्यति हेठिष्यतः हेठिष्यन्ति हेठिष्यसि हेठिष्यथः हेठिष्यथ हेठिष्यामि हेठिष्यावः हेठिष्यामः। लोटि हेठ्णातु हेठ्णीतात् हेठ्णीतां हेठ्णन्तु हेठान तदेव किमित्युच्यते हलश्नशानच्छौ इति। हेठान हेठ्णीतात् हेठ्णीतं हेठ्णीत हेठ्णानि हेठ्णाव हेठ्णाम लङि अहेठ्णात् अहेठ्णीताम् अहेठ्णन् अहेठ्णाः अहेठ्णीतम् अहेठ्णीत अहेठ्णाम् अहेठ्णीव अहेठ्णीम विधिलिङि हेठ्णीयात् हेठ्णीयातां हेठ्णीयुः हेठ्णीयाः हेठ्णीयातं हेठ्णीयात हेठ्णीयां हेठ्णीयाव हेठ्णीयाम आशिलिङि हेठ्यात् हेठ्यास्तां हेठ्यासुः हेठ्याः हेठ्यास्तं हेठ्यास्त हेठ्यासं हेठ्यास्व हेठ्यास्म लुङि अहेठीत अहेठिष्टाम् अहेठिषुः अहेठीः अहेठिष्टम् अहेठिष्ट अहेठिषम् अहेठिष्व अहेठिष्म लृङि अहेठिष्यत् अहेठिष्यताम् अहेठिष्यन् अहेठिष्यः अहेठिष्यतम् अहेठिष्यत अहेठिष्यम् अहेठिष्याव अहेठिष्याम इति इमानि रूपाणि अत्र भवन्ति। अग्रे धातुः अस्ति ग्रह उपादाने स्वरितेत् अर्थात् उभयपदी अस्ति। स्वरितञ्यतः कर्तृभिप्रायेत इत्यनेन अदुपदः स्वरितेत्वात् उभयपदी इति कथयति। कीति ङीति च सम्प्रसारणं समारयति ग्रहीज्येति ग्रहीज्या वैवदिवष्टि इत्यस्ति खलु। अतः लटः नाम तत्र परस्मैपदे रूपं दत्तं गृह्णाति गृह्णीते व्याख्याता कथयति गृह्णाति गृह्णीते इति गृह्णीते इति आत्मनेपदे कथयति। श्ना प्रत्ययस्य ङित्वात् रेफस्य सम्प्रसारणे पूर्वरूपमिति भावः इति। परस्मैपदपक्षे गृह्णाति गृह्णीतः गृह्णन्ति गृह्णासि गृह्णीतः गृह्णीथ गृह्णामि गृह्णीवः गृह्णीमः लटि गृह्णीते गृह्णाते गृह्णते गृह्णीषे गृह्णाथे गृह्णीध्वे गृह्णे गृह्णीवहे गृह्णीमहे लिटि जग्राह जगृहतुः जगृहुः जग्राहिथ जगृहथुः जगृह जग्राह जग्रह जगृहिव जगृहिम लिटि जगृहे जगृहाते जगृहिरे जगृहिषे जगृहाते जगृहिड्वे जगृहिध्वे जगृहे जगृहिवहे जगृहिमहे लुटि क्षन्तव्यः। परन्तु अणालि अणालि क्षन्तव्यः लिटि व्याख्याता कश्चन विशेषं कथयन् अस्ति। अणालि द्वित्वे कृते लिट्यभ्यासस्योभयेषामिति सम्प्रसारणे उरदत्वे रपरत्वे हलादिशेषे अभ्यासच्युत्वे उबधावृद्धिः जग्राह अतुसादु ङितिपरत्वात् ग्रहीज्या इति सम्प्रसारणे कृते द्वित्वादि जगृहतुः जगृहुः जगृहिथ जगृहथुः जगृह जग्राह जग्रह जगृहिव जगृहिम नाम प्रक्रियां स्मारयति तावदेव इति। आत्मनेपदपक्षेपि कथयति जगृहे जगृहाते जगृहिरे जगृहिषे जगृहाथे जगृहिष्ठे जगृहिध्वे जगृहे जगृहे जगृहिवहे जगृहिमहे इति इमानि रूपाणि कथयति। लुटि तु कश्चन विशेषः अत्र वर्तते। सः विशेषः अधुना द्रष्टव्यः अस्ति। आम् तत्र गृहीता इत्यादीनि रूपाणि साधनीयानि सन्ति। तत्र सूत्रं पठ्यते ग्रहो लिटि दीर्घः इत्यस्ति एवं खलु। तत्र ग्रहः इति पञ्चमी विभक्तेः एकवचनान्तं भवति। अलिटि इति सप्तम्यन्तं भवति। दीर्घः इति प्रथमान्तं भवति। त्रीणि पदानि अस्मिन् सूत्रे भवन्ति। आम् तत्र
किं कथयति व्याख्याता ग्रह इति दिग्योगे पञ्चमी आर्धधातुकस्येडवलादेः इत्यतः इडित्यनुवृत्तं षष्ठ्यन्तं विपरिणम्यते एकाच उपदेशेऽनुदात्तात् इत्यतः एकाच इति च तदाह एकाच इति सूत्रार्थः द्रष्टव्यः एकाचः ग्रहेः विहितस्य इटः दीर्घः स्यात् न तु लिटि लिटि एषा व्यवस्था नास्ति इति कथयति व्याख्याता प्रत्युदाहरणं चिन्तयति एकाचः किं यङ् लुगिमाभूत् जागृहीता जागृहिता विहितस्य इति किं ग्राहितम् अणिलोपे कृते ग्रहधातोः परत्वे अपि विहितत्वाभावात् इटो न दीर्घः अग्रे कथयति न च अणिलोपस्य स्थानिवत्वात् न ग्रहधातोः परः इडिति वाच्यं दीर्घविधौ स्थानिवत्वनिषेधात् अलिटि इत्यस्य फलमाह लिटि तु जग्रहित इति तत्पूर्वं दृष्टं खलु तर्हि लुटिरूपाणि आदौ वदामः कथं भवन्ति गृहीता गृहीतारौ गृहीतारः गृहीतासि गृहीतास्थः गृहीतास्थ गृहीतास्मि गृहीतास्वः गृहीतास्मः आत्मनेपदपक्षे गृहीता गृहीतारौ गृहीतारः गृहीतासे गृहीतासाथे गृहीताध्वे गृहीताहे गृहीतास्वहे गृहीतास्महे एवं खलु इदानीम् अग्रे लुट् लकारः भवति लुटि नैव लृट् लकारः खलु भवति तस्य परस्मैपदपक्षे गृहीष्यति गृहीष्यतः गृहीष्यन्ति गृहीष्यसि गृहीष्यथः गृहीष्यथ गृहीष्यामि गृहीष्यावः गृहीष्यामः लृटि गृहीष्यते गृहीष्येते गृहीष्यन्ते गृहीष्यसे गृहीष्येथे गृहीष्यध्वे गृहीष्ये गृहीष्यावहे गृहीष्यामहे लोटि गृह्णीतात् नैव गृह्णातु गृह्णीतात् गृह्णीतां गृह्णन्तु गृह्णीतात् नैव गृहाण गृह्णीतात् गृहाण तदेव हलश्नशानद्धौ गृहाण गृह्णीतात् गृह्णीतं गृह्णीत गृह्णानि गृह्णाव गृह्णाम लोटि नैव परस्मैपदे लोटि उक्तानि खलु इदानीम् आत्मनेपदपक्षे गृह्णीतां गृह्णातां गृह्णतां गृह्णीष्व गृह्णाथां गृह्णीध्वं गृह्णै गृह्णावहै गृह्णामहै लङि परस्मैपदे अगृह्णात् अगृह्णीताम् अगृह्णन् अगृह्णाः अगृह्णीतम् अगृह्णीत अगृह्णाम् अगृह्णीव अगृह्णीम आत्मनेपदपक्षे अगृह्णीत अगृह्णी अगृह्णाताम् अगृह्णत अगृह्णीथाः अगृह्णाथाम् अगृह्णीध्वम् अगृह्णीमहि अगृह्णीमहि विधिलिङ्गि परस्मैपदपक्षे तत्र गृह्णीयात् गृह्णीयातां गृह्णीयुः गृह्णीयाः गृह्णीयातं गृह्णीयात गृह्णीयां गृह्णीयाव गृह्णीयाम आत्मनेपदपक्षे गृह्णीत गृह्णीयातां गृह्णीरन् गृह्णीथाः गृह्णीयाथां गृह्णीध्वं गृह्णीय गृह्णीवहि गृह्णीमहि परस्मैपद एवम् आशीर्लिङ्गि इदानीं गृह्यात् इति एकं रूपं मूले दत्तमस्ति व्याख्याता कथयति आशीर्लिङ्गि यासुटः कित्वात् सम्प्रसारणम् इति भावः एवं खलु अतः गृह्यात् गृह्यास्तां गृह्यासुः गृह्याः गृह्यास्तं गृह्यास्ता गृह्यासं गृह्यास्व गृह्यास्म व्याख्याता कथयति अग्रे लिङ्गस्तञ्ज्ञाः गृहीषीष्ट कथयति ग्रहोलिदीर्घः इति दीर्घः न लिङि इति इटो दीर्घनिषेधस्तु न तत्र वृत इत्यनुवृत्तेः अगृहीष्टां ग्रहोलिदीर्घः इति दीर्घः अगृहीषुः एवं खलु नैव अगृहीष्ट इति तु अग्रे गतं खलु अगृहीष्टाम् इति लुङ् अस्ति अस्तु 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 तर्हि आदौ आशीर्लिङि आत्मनेपदरूपाणि कथयामः एवं खलु गृहीषीष्ट गृहीषीयास्तां गृहीषीरन् गृहीषीष्ठाः गृहीषीयास्थां गृहीषीध्वं गृहीषीय गृहीषीवहि गृहीषीमहि इदानीम् अग्रे मूले उच्यते खलु हम्यन्तक्षणश्वसजागरणिषु वेदिताम् इति अस्ति खलु सूत्रम् इति न वृद्धिः नाम यदेन वृद्धिः न भवति
हम्यन्तक्षणश्वसजागृणी श्वेदितां हम्यन्त कथं भवति अयं ग्रह इति धातुः अस्ति खलु हकारान्तः अस्ति खलु अतः वृद्धिः न भवति अतः अग्रहीष्टा अग्रहीषाताम् अग्रहीषात् नैव परस्मैपदपक्षे अगृहीत अगृहीष्ट अगृहीष्टाम् अगृहीषुः अगृहीः अगृहीष्टम् अगृहीष्ट अगृहीषम् अगृहीष्व अगृहीष्म एवं खलु अत्रैव कथयन्नस्ति व्याख्यातः अगृहीष्टां ग्रहोलिटि इति दीर्घः अगृहीषुः अग्रहीः इत्यादि तानि उक्तानि एव लुङस्तञ्ज्ञाः अगृहीष्ट मूले अगृहीष्ट अगृहीष अगृहीषाताम् अगृहीषत व्याख्यातः कृते ग्रहोलिटि दीर्घः इति ग्रहोलिटि दीर्घः इति दीर्घः अगृहीषत अगृहीष्ठाः इत्यादि सुगमं वदामः तर्हि रूपाणि अगृहीष्ट अगृहीषाताम् अगृहीषत अगृहीष्ठाः अगृहीषाथाम् अगृहीध्वम् अगृहीषि अगृहीष्वहि अगृहीष्महि लृङि परस्मैपदपक्षे अगृहीष्यत् अगृहीष्यताम् अगृहीष्यन् अगृहीष्यः अगृहीष्यतम् अगृहीष्यत अगृहीष्यम् अगृहीष्याव अगृहीष्याम आत्मनेपदपक्षे अगृहीष्यत अगृहीष्येताम् अगृहीष्यन्त अगृहीष्यथाः अगृहीष्येथाम् अगृहीष्यध्वम् अगृहीष्ये अगृहीष्यावहि अगृहीष्यामहि इति इमानि रूपाणि भवन्ति अग्रे व्याख्याता कथयति इति श्रीवासुदेवदीक्षितविदुषा विरचितायां सिद्धान्तकौमुदीव्याख्यायां बालमनोरमाख्यायां षण्विकरणनिरूपणं समाप्तम् सम्यक् मूले च इति तिङन्ते क्रियादिप्रकरणम् एवञ्च क्रियादिप्रकरणम् अत्र सम्पन्नं भवति श्रौत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिरहर्दिपन्तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः एवञ्च षष्ठः एषः पाठः क्रियादिप्रकरणस्य सम्पन्नताङ्गतः सम्पन्नताञ्च गतमिदं प्रकरणम् अग्रिमं प्रकरणमादाय अग्रिमे पाठे पुनः उपस्थिताः भवामः नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः